विष्णवे नमः। अन्ययजमानस्य गोत्रोत्पन्नस्य कश्यपगोत्रोत्पन्नस्य मनोजदासनामधेयस्य सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन नारिकेलफलं समर्पयामि। अन्ययजमानस्य वसिष्ठा च कश्यपगोत्रोत्पन्नस्य मिस्टर संजय देशपांडे नामधेयस्य सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन नारिकेलफलं समर्पयामि। अन्ययजमानस्य काश्यपगोत्रोत्पन्नस्य प्रशान्तनारायणन् नामधेयस्य सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन नारिकेलफलं समर्पयामि। विष्णवे नमः। विष्णवे नमः। ओम अन्ययजमानस्य काश्यपगोत्रोत्पन्नस्य मनोजदासनामधेयस्य सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन पुष्पाणि समर्पयामि। अन्ययजमानस्य नागलगोत्रोत्पन्नस्य बी डोलेश्वर दिवाकर नामधेयस्य सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन पुष्पाणि समर्पयामि। ओम अन्ययजमानस्य काश्यपगोत्रोद्भवाय दिव्यानाम्न्याः सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन पुष्पाणि समर्पयामि। ओम अन्ययजमानस्य काश्यपगोत्रोत्पन्नस्य मनोजदासनामधेयस्य सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन पुष्पमालां समर्पयामि। अन्ययजमानस्य वसिष्ठा च कश्यपगोत्रोत्पन्नस्य मिस्टर संजय देशपांडे नामधेयस्य सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन पुष्पमालां समर्पयामि। अन्ययजमानस्य नागलगोत्रोत्पन्नस्य बी डोलेश्वर दिवाकर नामधेयस्य सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन पुष्पमालां समर्पयामि। अन्ययजमानस्य गार्गगोत्रोत्पन्नस्य मिक्की केडिया नामधेयस्य स्वाति नाम्न्याः सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन पुष्पमालां समर्पयामि। ओम अन्ययजमानस्य कश्यपगोत्रोत्पन्नस्य सीमाशाही नामधेयस्य सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन कमलपुष्पं समर्पयामि। अन्ययजमानस्य कश्यपगोत्रोत्पन्नस्य मनोजदासनामधेयस्य सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन कमलपुष्पं समर्पयामि। अन्ययजमानस्य हरितं गोत्रोत्पन्नस्य राजगोपालन् नामधेयस्य सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन कमलपुष्पं समर्पयामि। अन्ययजमानस्य कौण्डिन्यस्य गोत्रोत्पन्नस्य मूलानक्षत्रोजातस्य कोमुला वेङ्कटशिवरामप्रसाद नामधेयस्य सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन कमलपुष्पं समर्पयामि। अन्ययजमानस्य वसिष्ठा च कश्यपगोत्रोत्पन्नस्य मिस्टर संजय देशपांडे नामधेयस्य सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन कमलपुष्पं समर्पयामि। अन्ययजमानस्य नागलगोत्रोत्पन्नस्य बी डोलेश्वर दिवाकर नामधेयस्य पूर्वसङ्कल्पितोच्चार्यमाणेन कमलपुष्पं समर्पयामि। अन्ययजमानस्य बण्डपेलगोत्रोत्पन्नस्य नवीन कुमार नामधेयस्य सेषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन कमलपुष्पं समर्पयामि। अन्ययजमानस्य अनामिका घोष नामधेयस्य
सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन कमलपुष्पं समर्पयामि अन्ययजमानस्य अत्रै गोत्रोत्पन्नस्य श्रुति आर् नामन्याः पूर्वसङ्कल्पितोच्चार्यमाणेन कमलपुष्पं समर्पयामि अन्ययजमानस्य सुवर्णसगोत्रोत्पन्नस्य पेञ्जर्ला ज्योतिनाम्न्याः सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन कमलपुष्पं समर्पयामि अन्ययजमानस्य कपिलन्यास गोत्रोत्पन्नस्य अश्विनीनक्षत्रे मेषराशो जातायाः संगीताकर्णनी नाम्न्याः सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन कमलपुष्पं समर्पयामि अन्ययजमानस्य श्रीविष्णुगोत्रोत्पन्नस्य कर्काटक आश्लेषनक्षत्रे कर्काटकराशो जातस्य दिनेश कुमार कोण्डुगुरी नामधेयस्य सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन कमलपुष्पं समर्पयामि अन्ययजमानस्य भारद्वाजगोत्रोत्पन्नस्य श्रेयश्रीमिश्रानाम्न्याः सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन कमलपुष्पं समर्पयामि अन्ययजमानस्य काश्यपगोत्रोत्पन्नस्य उत्तराभाद्रानक्षत्रे धनुराशो जातस्य मिस्टर संजीव कट्टेरमल नामधेयस्य सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन कमलपुष्पं समर्पयामि अन्ययजमानस्य कश्यपगोत्रोत्पन्नस्य मनोजदास नामधेयस्य सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन खाद्यं मधुरखाद्यं समर्पयामि अन्ययजमानस्य सुवर्णसगोत्रोत्पन्नस्य पेञ्जर्ला ज्योतिनाम्न्याः सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन मधुरखाद्यं समर्पयामि अन्ययजमानस्य कपिलन्यासगोत्रोत्पन्नस्य अश्विनीनक्षत्रे मेषराशो जातायाः संगीताकूर्णनी नाम्न्याः सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन मधुरखाद्यं समर्पयामि अन्ययजमानस्य काश्यपगोत्रोत्पन्नस्य उत्तराभाद्रानक्षत्रे मिथुनराशो जातस्य मिस्टर संजीव कट्टेर्मल नामधेयस्य सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन मधुरखाद्यं समर्पयामि अन्ययजमानस्य विष्णुगोत्रोत्पन्नस्य बिण्डिया मृगशिरानक्षत्रो जातायाः सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन मधुरखाद्यं समर्पयामि ओम अन्ययजमानस्य काश्यपगोत्रोत्पन्नस्य सीमासैः नाम्न्याः सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीपत्रं तुलसीमालां समर्पयामि ओम अन्ययजमानस्य काश्यपगोत्रोत्पन्नस्य मनोजदास नामधेयस्य सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि अन्ययजमानस्य शाण्डिल्यगोत्रोत्पन्नस्य अमित तिवारी नामधेयस्य सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि अन्ययजमानस्य वशिष्ठा च काश्यपगोत्रोत्पन्नस्य मिस्टर संजय देशपांडे नामधेयस्य सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि अन्ययजमानस्य नागलगोत्रोत्पन्नस्य बी दोलेश्वर दिवाकर नामधेयस्य सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि अन्ययजमानस्य अनिल अलीमन् गोत्रोत्पन्नस्य निशा रॉय नाम्न्याः सैषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि अन्ययजमानस्य अत्रेय गोत्रोत्पन्नस्य श्रुति आर् नाम्न्याः सैषा सर्वेषां सकुटुम्बानां
पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि। अन्ययजमानस्य सुवर्णसगोत्रोत्पन्नस्य पेञ्जर्लाज्योतिनाम्न्याः स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि। अन्ययजमान्यः अहुजानाम्न्याः अहुजागोत्रोत्पन्नस्य टीनानाम्न्याः स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि। अन्ययजमानस्य कपिलन्यासगोत्रोत्पन्नस्य अश्विनीनक्षत्रमेषराशो जातायाः सङ्गीताकर्णनीनाम्न्याः स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि। अन्ययजमानस्य शिवगोत्रोत्पन्नस्य जयलक्ष्मीप्रियानाम्न्याः स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि। अन्ययजमानस्य श्रीविष्णुगोत्रोत्पन्नस्य आश्लेषनक्षत्रे कर्काटकराशौ जातस्य दिनेशकुमार कोण्डुगुरिनाम्न्याः स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि। अन्ययजमानस्य काश्यपगोत्रोत्पन्नस्य पूर्वाषाढनक्षत्रे धनुर्राशौ जातस्य संजीव कट्टेर्मल् नामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि। अन्ययजमानस्य काश्यपगोत्रोत्पन्नस्य सुनील विश्वास नामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि। अन्ययजमानस्य पैडिपल्पालगोत्रोत्पन्नस्य श्रीकृष्णभगवान् नामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि। अन्ययजमानस्य श्रीलाकुला गोत्रोत्पन्नस्य लक्ष्मीशुद्धसन्तोषनामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि। अन्ययजमानस्य कौशिकगोत्रोत्पन्नस्य कार्तिकेयन् केयस् नामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन तुलसीमालां समर्पयामि। ॐ अन्ययजमानस्य कश्यपगोत्रोत्पन्नस्य मनोजदास नामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन वस्त्रं समर्पयामि। अन्ययजमानस्य काश्यपगोत्रोत्पन्नस्य आर्यन्नकाश्यपनामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन पीतवस्त्रं समर्पयामि। विष्णवे नमः विष्णवे नमः विष्णवे नमः। अन्ययजमानस्य नागलागोत्रोत्पन्नस्य दोलेश्वर दिवाकर नामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन केसरजलं समर्पयामि। ॐ विष्णवे नमः विष्णवे नमः विष्णवे नमः। अन्ययजमानस्य कश्यपगोत्रोत्पन्नस्य सीमासै नामधेयनाम्न्याः स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन केसरजलं समर्पयामि। अन्ययजमानस्य काश्यपगोत्रोत्पन्नस्य मनोजदास नामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन केसरजलं समर्पयामि। अन्ययजमानस्य भारद्वाजगोत्रोत्पन्नस्य प्रशान्तारद्विवेदी नामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन केसरजलं समर्पयामि। अन्ययजमानस्य काश्यपगोत्रोत्पन्नस्य पवनकुमार आर्यनामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन केसरजलं समर्पयामि। अन्ययजमानस्य हरितस्य गोत्रोत्पन्नस्य रवीन्द्रकुमार कुलकर्णी नामधेयस्य स
स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन केसरजलं समर्पयामि अन्ययजमानस्य सुवर्णसगोत्रोत्पन्नस्य पेञ्जर्लाज्योतिनाम्न्याः स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन केसरजलं समर्पयामि अन्ययजमानस्य काश्यपगोत्रोत्पन्नस्य सुनील चौधरी नामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन केसरजलं समर्पयामि अन्ययजमानस्य काश्यपगोत्रोत्पन्नस्य दिव्यामदन्नमोहन वर्षे गुप्ता नामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन केसरजलं समर्पयामि अन्ययजमानस्य कुल्लार् नामधेये गोत्रोत्पन्नस्य कमलदीपन सिंह नामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन केसरजलं समर्पयामि अन्ययजमानस्य भारद्वाजगोत्रोत्पन्नस्य श्रेयश्रीमिश्रा नाम्न्याः स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन केसरजलं समर्पयामि अन्ययजमानस्य मधखल्ला गोत्रोत्पन्नस्य संदीप हल्देर नामधेयस्य स एषा सर्वेषां सकुटुम्बानां पूर्वसङ्कल्पितोच्चार्यमाणेन केसरजलं समर्पयामि।